श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 85तमः सर्गः। तस्य तद्वचनं श्रुत्वा राघवः शोककर्षितः नोपधारयते व्यक्तं यदुक्तं तेन रक्षसा। ततो धैर्यम् अवष्टभ्य रामः परपुरञ्जयः विभीषणमुपासीनम् उवाच कपिसन्निधौ। नैऋताधिपते वाक्यं यदुक्तं ते विभीषण भूयस्तच्छ्रोतुमिच्छामि ब्रूहि यत् ते विवक्षितम्। राघवस्य वचः श्रुत्वा वाक्यं वाक्यविशारदः यत्तत् पुनरिदं वाक्यं बभाषे स विभीषणः। यथा ज्ञप्तं महाबाहो त्वया गुल्मनिवेशनं तत्तथानुष्ठितं वीर त्वद्वाक्यसमनन्तरम्। तान्यनीकानि सर्वाणि विभक्तानि समन्ततः विन्यस्तायूथपाश्चैव यथा न्यायं विभागशः। भूयस्तु मम विज्ञाप्यम् तच्छृणुष्व महायशः त्वय्यकारणसन्तप्ते सन्तप्तहृदया वयम्। त्यज राजन्निमं शोकं मिथ्यासन्तापमागतम् तदियं त्यज्यतां चिन्ता शत्रुहर्षविवर्धनी। उद्यमः क्रियतां वीर हर्षः समुपसेव्यताम्। प्राप्तव्या यदि ते सीता हन्तव्याश्च निशाचराः रघुनन्दन वक्ष्यामि श्रूयतां मे हितं वचः। साद्वयं यातु सौमित्रिः बलेन महतावृतः निकुम्भिलायां सम्प्राप्य हन्तुं रावणिमाहवे। धनुर्मण्डलनिर्मुक्तैः आसीविषविषोपमैः शरैर्हन्तुं महेश्वासः रावणिं समितिञ्जयः। तेन वीर्येण तपसा वरदानात् स्वयंभुवः अस्त्रं ब्रह्मशिरः प्राप्तं कामगाश्च तुरङ्गमाः। स एष सह सैन्येन प्राप्तः किल निकुम्भिलाम् यद्युत्तिष्ठेत्कृतं कर्म हतान् सर्वांश्च विद्धिनः। निकुम्भिलाम् असम्प्राप्तम् अहुताग्निं च यो रिपुः त्वामततायिनं हन्यात् इन्द्रशत्रोः स ते वधः। वरो दत्तो महाबाहो सर्वलोकेश्वरेण वै इत्येवं विहितो राजन् वधस्तस्यैष धीमतः। वधायेन्द्रजितो राम सन्दिशस्व महाबल हते तस्मिन् हतं विद्धि रावणं ससुहृज्जनम्। विभीषणवचः श्रुत्वा राघवो वाक्यमब्रवीत् जानामि तस्य रौद्रस्य
मायां सत्यपराक्रम स हि ब्रह्मास्त्रवित् प्राज्ञः महामायो महाबलः करोत्यसंज्ञान् संग्रामे देवान् सवरुणानपि तस्यान्तरिक्षे चरतः रथस्तस्य महायशः न गतिर्ज्ञायते तस्य सूर्यस्येवाभ्रसंप्लवे राघवस्तु रिपोर्ज्ञात्वा मायावीर्यं दुरात्मनः लक्ष्मणं कीर्तिसम्पन्नम् इदं वचनमब्रवीत् यद्वानरेन्द्रस्य बलं तेन सर्वेण संवृतः हनुमत्प्रमुखैश्चैव यूथपैः सह लक्ष्मणा जाम्बवेन क्षपतिना सह सैन्येन संवृतः जहितं राक्षससुतं मायाबलविशारदम् अयं त्वां सचिवैः सार्धं महात्मा रजनीचरः अभिघ्नस्तस्य देशस्य पृष्ठतोऽनुगमिष्यति राघवस्य वचः श्रुत्वा लक्ष्मणः स विभीषणः जग्राह कार्मुकश्रेष्ठम् अत्यद्भुतपराक्रमः सन्नद्धः कवची खड्गी सशरो हेमचापधृत् रामपादा उपस्पृश्य हृष्टः सौमित्रिरब्रवीत् अद्य मत्कार्मुकोन्मुक्ताः शरानिद्भिद्य रावणिं लङ्काम् अभिपतिष्यन्ति हंसाः पुष्करिणीमिव अद्यैव तस्य रौद्रस्य शरीरं मामकाः शराः विधमिष्यन्ति भित्त्वा तं महाचापगुणच्युताः स एव मुक्त्वा द्युतिमान् वचनं भ्रातुरग्रतः स रावणिवधाकाङ्क्षी लक्ष्मणस्त्वरितो ययौ सोऽभिवाद्य गुरोः पादौ कृत्वा चापि प्रदक्षिणं निकुम्भिलाम् अभिययौ चैत्यं रावणिपालिताम् विभीषणेन सहितः राजपुत्रः प्रतापवान् कृतस्वस्त्ययनो भ्रात्रा लक्ष्मणः त्वरितो ययौ वानराणां सहस्रैस्तु हनुमान् बहुभिर्वृतः विभीषणश्च सामात्यः तदा लक्ष्मणमन्वगात् महता हरिसैन्येन सवेगम् अभिसंवृतः रुक्षराजबलं चैव ददर्श पथि विष्ठितम् स गत्वा दूरमध्वानं सौमित्रिः मित्रनन्दनः राक्षसेन्द्रबलं दूरात् अपश्यद्व्यूहमास्थितम् स तं प्राप्य धनुष्पाणिः मायायोगमरिन्दमः तस्थौ ब्रह्मविधानेन विजेतुं रघुनन्दनः विभीषणेन सहितः राजपुत्रः प्रतापवान् अंगदेन च वीरेण तथानिलसुतेन च विविधममलशस्त्रभास्वरं तत् ध्वजगहनं विपुलं महारथैश्च प्रतिभयतममप्रमेयवेगं
तिमिरमिव द्विषतां बलं विवेश। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 85तमः सर्गः।